जीवातुश्च च जीवातुर्जीवातुश्च मे च जीवातुर्जीवातुश्च मे च मे दीर्घाजुत्वं दीर्घाजुत्वं मे च मे दीर्घाजुत्वं मे दीर्घाजुत्वं दीर्घाजुत्वं मे दीर्घाजुत्वं च दीर्घाजुत्वं मे दीर्घाजुत्वं च दीर्घाजुत्वं च दीर्घाजुत्वं दीर्घाजुत्वं च मे च दीर्घाजुत्वं दीर्घाजुत्वं च मे दीर्घाजुत्वमिति दीर्घाजुत्वं च मे च मे न मित्रमनमित्रं मे च मे न मित्रं मे न मित्रमनमित्रं मे न मित्रं च न मित्रं मे न मित्रं च अनमित्रं च जानमित्रमनमित्रं च मे च नमित्रमनमित्रं च मे च मे भजमभजं मे च मे भजं मे भजमभजं मे भजं च भजं मे भजं च अभजं च भजमभजं च मे च भजमभजं च मे च मे सुखगं सुखं मे च मे सुखं सुखं मे सुखं च सुखं मे सुखं च सुखं च सुखगं सुखं च मे च सुखगं सुखं च मे च मे सुखमिति सुखं च मे च मे सजनकुं सजनं मे च मे सजनं सजनं मे सजनं च सजनं मे सजनं च सजनं च सजनकुं सजनं च मे च सजनकुं सजनं च मे च मे सूषा सूषा मे च मे सूषा सूषा मे सूषा च सूषा मे सूषा च सूषा च सूषा सूषा च मे च सूषा सूषा च मे सूषेति सूषा च मे च मे सुदिनकुं सुदिनं मे च मे सुदिनं सुदिनकुं सुदिनं मे सुदिनं च सुदिनं मे सुदिनं च सुदिनं च सुदिनकुं सुदिनं च मे च सुदिनकुं सुदिनं च मे सुदिनमिति सुदिनं च मे च मे म इति मे सृजमेवावरुन्धे शीते वाते पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे सर्वे जनाः सुखिनो भवन्तु।